नमस्कारः मित्राणि, नमो नमः। संस्कृतसम्भाषणकक्षायाम् इतोपि कालबोधिनी अस्य पुस्तकस्य वयम् अध्ययनं कुर्मः। तर्हि आगच्छन्तु, अहं स्वागतं करोमि। एतेषां प्रश्नानाम् उत्तरं वदन्तु आवरणे विद्यमानस्य शब्दस्य साहाय्येन। मित्राणि, एकः शब्दः आवरणे दत्तमस्ति। या आवरणे दत्तमस्ति तेषां वयं नूतनं वाक्यं निर्माणं कुर्मः। इत्युक्ते उत्तरं वयं लिखामः, वक्तुं शक्नुमः। यथा भवान् भवती विद्यालयं गच्छति वा? तर्हि आवरणे दत्तमस्ति आम्। तर्हि वयम् उत्तरं दास्यामः। तर्हि कथं दास्यामः? तर्हि आम्, अहं विद्यालयं गच्छामि इति या आवरणे दत्तं शब्दमस्ति तेषां योजनं कृत्वा वयं नूतनानि वाक्यानि निर्माणं कर्तुं शक्नुमः। भवान् भवती पठति वा? आवरणे दत्तमस्ति न अहं न पठामि। भवान् भवती पेटिकां नयति वा? आवरणे दत्तमस्ति न। तर्हि उत्तरं किं भविष्यति? न अहं पेटिकां न नयामि इति। अग्रे अस्ति भवान् भवती प्रश्नं पृच्छति वा? आवरणे दत्तमस्ति आम्। तर्हि उत्तरं किं भविष्यति? आम्, अहं प्रश्नं पृच्छामि इति। अग्रे अस्ति भवान् भवती संस्कृतं जानाति वा? आवरणे दत्तमस्ति आम्। उत्तरं किं भविष्यति? आम्, अहं संस्कृतं जानामि इति। भवान् भवती योगासनं करोति वा? आवरणे दत्तमस्ति आम्। अहं योगासनं करोमि इति। वयं या आवरणे दत्तानि शब्दानि सन्ति तर्हि वयं नूतनं वाक्यं निर्माणं कर्तुं शक्नुमः। भवान् भवती चित्रगीतं शृणोति वा? न अहं चित्रगीतं न शृणोमि इति। भवान् भवती लेखनीं ददाति वा? आवरणे दत्तमस्ति न। उत्तरं किं भविष्यति? न अहं लेखनीं न ददामि इति। भवान् भवती मधुरम् इच्छति वा? आवरणे दत्तमस्ति आम्। तर्हि उत्तरं किं भविष्यति? आम्, अहं मधुरम् इच्छामि। अग्रे अस्ति भवान् भवती आसन्दे उपविशति वा? आवरणे दत्तमस्ति न। उत्तरं किं भविष्यति? न अहम् आसन्दे न उपविशामि। अग्रे अस्ति भवान् भवती नूतनं वाहनं क्रीणाति वा? आवरणे दत्तमस्ति आम्। उत्तरं किं भविष्यति? आम्, अहं नूतनं वाहनं क्रीणामि। तर्हि एका सूचना अस्ति मित्राणि। वा इति स्थाने किम् इत्यस्य प्रयोगः अपि कर्तुं शक्यते इति। प्रश्नवाचक यदा वयं निर्माणं कुर्मः तदा वयं वा किम् इतयोः शब्दयोः प्रयोगः वयं कर्तुं शक्नुमः। अग्रे अस्ति उत्तमपुरुषस्य बहुवचनानि रूपाणि जानन्तु। अहं तिष्ठामि एकवचने अस्ति। बहुवचने किं भविष्यति? वयं तिष्ठामः। अहं स्मरामि बहुवचने किं भविष्यति? वयं स्मरामः इति। अहं प्रेषयामि बहुवचने वयं प्रेषयामः। अहं गायामि बहुवचने भविष्यति वयं गायामः। अग्रे अस्ति अहं स्थापयामि बहुवचने किं भविष्यति? वयं स्थापयामः। अग्रे अस्ति अहं भवामि बहुवचने उत्तमपुरुषस्य कृते वयं भवामः। मित्राणि, उत्तमपुरुषस्य कृते एकवचने किं भविष्यति? बहुवचने किं भविष्यति? वयम् अवगतवन्तः, ज्ञातवन्तः। इतोपि नूतनानि वाक्यानि निर्माणं वयं करिष्यामः। तर्हि अग्रे किम् अस्ति? उत्तमपुरुषस्य उचितरूपेण रिक्तस्थानं पूरयन्तु इति। तर्हि उत्तमपुरुषस्य वयं रिक्तस्थानं पूरयामः। यथा अहं वदामि एकवचने अस्ति, बहुवचने किं भविष्यति इति वयं लिखामः। अहं वदामि, वयं वदामः इति।
अग्रे अस्ति अहं हसामि, वयं हसामः, अहं पिबामि, वयं पिबामः इति एकवचनस्य बहुवचनस्य कृते प्रयोगं कर्तुं शक्नुमः। अहं लिखामि, वयं लिखामः, अहं धावामि, वयं धावामः, अहं पश्यामि, वयं पश्यामः, अहं नयामि, वयं नयामः। मित्राणि, वयम् एकवचने उत्तमपुरुषे किं भविष्यति, बहुवचने किं भविष्यति वयं पठितवन्तः। अग्रे पश्यामः किमस्ति। एतेषाम् उत्तराणां प्रश्नवाक्यानि वदन्तु। तर्हि मित्राणि, इदानीम् उत्तरं लिखितमस्ति, प्रश्ननिर्माणं कथं कर्तुं शक्नुमः इति वयं ज्ञास्यामः। यथा न वयं क्रिकेटः न क्रीडामः, तर्हि प्रश्ननिर्माणं कथं भविष्यति, भवन्तः भवत्यः क्रिकेट क्रीडन्ति वा इति प्रश्ननिर्माणं वयं कर्तुं शक्नुमः। तर्हि अग्रे अस्ति, अग्रे वयं पठामः। आम् वयं महामस्तकाभिषेकार्थं गच्छामः इति उत्तरमस्ति। प्रश्ननिर्माणं कथं कर्तुं शक्नुमः, भवन्तः भवत्यः महामस्तकाभिषेकार्थं गच्छन्ति वा इति प्रश्ननिर्माणं कुर्मः। अग्रे अस्ति आम् वयं गृहपाठं लिखामः। प्रश्ननिर्माणं कथं भविष्यति, भवन्तः भवत्यः गृहपाठं लिखन्ति वा इति प्रश्ननिर्माणं जातम्। अग्रे अस्ति न वयम् अद्य अत्र न तिष्ठामः। प्रश्ननिर्माणं किं भविष्यति, भवन्तः भवत्यः अद्य अत्र तिष्ठन्ति वा इति। आम् वयं प्रतिदिनं कार्याणि कुर्मः। प्रश्ननिर्माणं किं भविष्यति, भवन्तः भवत्यः प्रतिदिनं कार्याणि कुर्वन्ति वा इति। न वयं प्रातःकाले दूरदर्शनं न पश्यामः। प्रश्ननिर्माणं किं भविष्यति, भवन्तः भवत्यः प्रातःकाले दूरदर्शनं पश्यन्ति वा इति वयं प्रश्ननिर्माणं कर्तुं शक्नुमः। मित्राणि, किञ्चित् वयम् अग्रे चलामः। आम् वयं कथां पठामः। प्रश्ननिर्माणं किं भविष्यति, भवन्तः भवत्यः कथां पठन्ति वा। आम् वयं सम्यक् स्मरामः। प्रश्ननिर्माणं किं भविष्यति, भवन्तः भवत्यः सम्यक् स्मरन्ति वा। अग्रे अस्ति आम् वयं भरतनाट्यम् इच्छामः। तर्हि भवन्तः भवत्यः भरतनाट्यम् इच्छन्ति वा इति। आम् वयं तन्त्रीवार्ताः प्रेषयामः। प्रश्ननिर्माणं किं भविष्यति, भवन्तः भवत्यः तन्त्रीवार्ताः प्रेषयन्ति वा। न वयम् अधिकं कटु न खादामः। प्रश्ननिर्माणं किं भविष्यति, भवन्तः भवत्यः अधिकं कटु खादन्ति वा इति प्रश्ननिर्माणः जातः। अग्रे अस्ति जानीत्। तर्हि मित्राणि वयं पठामः केषाञ्चित् धातूनां रूपाणि विशिष्टानि भवन्ति, तानि वयं पठामः। तर्हि मित्राणि विशिष्टानि रूपाणि कथं चलति वयम् अग्रे पठिष्यामः। तर्हि आगच्छन्तु, अहं पठामि, भवन्तः ध्यानेन शृण्वन्तु इति सूचना अस्ति। करोति बहुवचने किं भविष्यति, कुर्वन्ति। एकवचने करोति, कुर्वन्ति बहुवचने। शृणोति बहुवचने, शृण्वन्ति। ददाति बहुवचने, ददति। शक्नोति बहुवचने किं भविष्यति, शक्नुवन्ति इति। प्राप्नोति एकवचने, बहुवचने प्राप्नुवन्ति। जानाति एकवचने, बहुवचने किं भविष्यति, जानन्ति। क्रीणाति एकवचने, बहुवचने किं भविष्यति, क्रीणन्ति। स्वीकरोति बहुवचने किं भविष्यति, स्वीकुर्वन्ति इति बहुवचने। रोदिति रुदन्ति इति बहुवचने। चिनोति चिन्वन्ति इति बहुवचने वदामः। गृह्णान्ति बहुवचने, गृह्णन्ति इति वयं प्रयोगः
कृतवन्तः विशिष्टानि रूपाणि। मित्राणि, भवन्तः अवगतवन्तः। तर्हि वयम् अग्रे चलामः। इतोपि कुत्र कुत्र प्रयोगं वयं कर्तुं शक्नुमः। आवरणे विद्यमानस्य क्रियापदस्य उचितं रूपम् उपयुज्य पूर्णं वाक्यं वदन्तु। तर्हि मित्राणि, अत्र रिक्तस्थाने दत्तानि सन्ति। वयं नूतनं शब्दं योजयामः। छात्राः संस्कृतं जानाति। तर्हि किं भविष्यति? छात्राः संस्कृतं जानन्ति इति। वैद्याः चिकित्सां करोति। तर्हि किं वैद्याः चिकित्सां कुर्वन्ति इति बहुवचने योजयामः। जनाः वस्त्राणि क्रीणाति। जनाः वस्त्राणि क्रीणन्ति इति शुद्धं। भागिन्यः भावगीतानि शृणोति। शुद्धं किं भविष्यति? भागिन्यः भावगीतानि शृण्वन्ति इति शुद्धं। बालकाः प्रयत्नेन ज्ञानं प्राप्नोति। बालकाः प्रयत्नेन ज्ञानं प्राप्नुवन्ति इति शुद्धं। वानराः फलानि गृह्णाति। बहुवचने किं भविष्यति? वानराः फलानि गृह्णन्ति इति। वयम् आवरणे दत्तानि शब्दाः वयं नूतनं बहुवचने कथं प्रयोगं कर्तुं शक्नुमः इति अवगतवन्तः। अग्रे अस्ति सैनिकाः देशसेवां कुर्वन्ति इति शुद्धं। करोति, कुर्वन्ति। एते पुस्तकानि ददाति। शुद्धं किं भविष्यति? एते पुस्तकानि ददति इति बहुवचने। धीराः तरणं कर्तुं शक्नोति। शुद्धं किं भविष्यति? धीराः तरणं कर्तुं शक्नुवन्ति इति वयं प्रयोगः कर्तुं शक्नुमः। अग्रे अस्ति बालकाः उच्चैः रोदिति। तर्हि किं भविष्यति? बालकाः उच्चैः रुदन्ति इति शुद्धं। ते चित्रं लेखितुं शक्नोति। ते चित्रं लेखितुं शक्नुवन्ति इति वयं शुद्धं लिखामः। धन्यवादः। नमो नमः। पुनः मिलामः। जयतु संस्कृतं, जयतु भारतं। जय हिंद।